नारायणं ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम्। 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 नारायणं
गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजं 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 वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजं
ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं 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 ऋषिकेशं गोविन्द
ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं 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 ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम्
ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं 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 ऋषिकेशं
गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं
हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेव हरिं कृष्णं
केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्द गरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम्
ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं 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 ऋषिकेशं गोविन्द
नारायणं ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् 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 नारायणं ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम्
ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं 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 ऋषिकेशं गोविन्दगरुडध्वजं
हरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजं वासुदेवहरिं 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 कृष्णं
केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम् नारायणं ऋषिकेशं गोविन्दगरुडध्वजम् वासुदेवहरिं कृष्णं केशवं प्रणमाम्यहम्